ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासाश्रयविधिप्रकरणे भवामः। अस्य प्रकरणस्य तत्र 11 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः बन्धुनि बहुव्रीहौ इति सूत्रं पठितं। तस्य कारीषगन्धीबन्धुः इति उदाहरणं दृष्टं। ततः वार्तिकमेकं पठितं। मातैं मातृकमातृषु वा इति। अस्य वार्तिकस्य क्रमशः कारीषगन्धीमातः, कारीषगन्ध्या मातः, कारीषगन्धीमातृकः, कारीषगन्ध्या मातृकः, गन्धीमाता, कारीषगन्ध्या माता एवं सम्प्रसारणविकल्पं पुरस्कृत्य अत्र अस्माभिः रूपाणि दृष्टानि, आहत्य 6 रूपाणि दृष्टानि। ततः परम् अस्माभिः सूत्रमारब्धम् इष्टकेशीकामालानां चितदूरभारिषु इति। अस्य सूत्रस्य तत्र इष्टकचितं पक्वेष्टकचितम् इति उदाहरणद्वयं दृष्टम्। द्वितीयम् उदाहरणं तावत् अस्माभिः चिन्त्यमानम् अस्ति। तस्य उदाहरणस्य एव इदानीं सिद्धिः कर्तव्या वर्तते। एवञ्च 12 पाठः अस्य प्रकरणस्य आरब्धो भवति। द्वितीयम् उदाहरणं किम्? इषीकतूलम् अपि च नाम एतद् इषीक् इति पूर्वपदे सति, अपि च तूल इति उत्तरपदे सति उदाहरणम्। इषीकतूलम् इति तत्र इषीकायाः तूलम् इति विग्रहः अस्माभिः दृष्टः। तत्र तदेव इषीका इत्यस्य अर्थः अपि अस्माभिः गतपाठे चर्चितः आसीत्। नाम तृणविशेषस्य शलाकाविशेषः इव यः तस्य तूलम् इति। तूलशब्दस्यापि बहवः अर्थाः सन्ति, भवितुम् अर्हन्ति। व्याख्याता अपि कथयन् अस्ति, पश्यन्तु। तूलम् अग्रम् षष्पम् इत्यन्ये इति। नाम अग्रभागः। कस्य अग्रभागः? इषीकायाः अग्रभागः। इषीका नाम तदेव शलाकाविशेषः। अथवा षष्पम् इत्यपि नामान्तरं तूलस्य भवति इति। षष्पं नाम तदेव तृणविशेषः। यद्यपि तूलम् इति कार्पासार्थे अपि क्वचित् प्रयुज्यते, परन्तु अन्येपि अर्थाः सन्ति। एवञ्च इषीकायाः तूलम् इति विग्रहे तदेव षष्ठीसमासः, प्रातिपदिकसंज्ञा सुबुलुक्, इषीकातूल इति लभ्यते। तत्र इष्टकेशिकामालानां चितदूलभारिषु इत्यनेन सूत्रेण इषीका इत्यत्र यः आकारः तस्य ह्रस्वः। उक्तं खलु सूत्रार्थे इष्टकादीनां तदन्तानां च पूर्वपदानां चितादिषु क्रमात् उत्तरपदेषु ह्रस्वः स्यात्। अतः तूल चितादिषु अत्र तूल इति शब्दः परतः अस्ति एव। अतः इषीका इत्यत्र अन्ते विद्यते यः आकारः तस्य ह्रस्वो भवति। अतः इषीकतूलम् इति उदाहरणं भवति सिद्धम्। अस्तु,
इति तु इषिकापूर्वपदस्य उदाहरणं दृष्टम्। इदानीम् इषीकान्तपूर्वपदे सति उदाहरणं किं तद् अग्रे कथयन् अस्ति। मुञ्जेषिकातूलम् इति मूले उक्तं खलु। मुञ्जेषिका इति न क, मुञ्जेषिकतूलं, मुञ्जेषिकतूलम् इति एवं खलु। तर्हि तत्र आदौ मुञ्जेषिका इति निर्मातव्यं। तत्र मुञ्जस्य ईशिका इति आदौ साध्यते, एवं किल। मुञ्जस्य ईशिका, मुञ्जः अपि कश्चन तृणभेदविशेषः एव। अतः मुञ्जस्य ईशिका इति विग्रहे षष्ठी तत्पुरुषसमासः भवति, मुञ्जेषिका इति लभ्यते, एवं किल। ततः परं तद् तूलशब्दः यथा परतः भवति तदा ततः पुनः अत्र समासः कर्तव्यः खलु। मुञ्जेषिकायाः तूलं मुञ्जेषिकतूलम् इति। अतः अत्रापि नाम पूर्वपदम् अस्माभिः अवलोक्यमानं वर्तते, इषीकान्तं वर्तते मुञ्जेषिका इति। अतः मुञ्जेषिकायाः तूलम् इत्यत्र पुनः षष्ठीसमासं कृत्वा प्रातिपदिकसंज्ञा सुब्लुक् तत्र मुञ्जेषीका तूल इत्यवस्थायाम् इष्टकेशिकामालानां चित्ततूलभारिषु इत्यनेन सूत्रेण मुञ्जेषीका इत्यत्र आकारस्य ह्रस्वः, मुञ्जेषीकतूलम् इति रूपं लभ्यते। व्याख्याता तु अत्र मुञ्जेषीकायास्तूलम् इति विग्रहम् उक्तवान्, तावदेव। अग्रिमम् उदाहरणं द्रष्टव्यं वर्तते। अन्तिमौ शब्दौ अवशिष्टौ वर्तेते सूत्रे, नाम पूर्वपदत्वेनापि उत्तरपदत्वेनापि इति। पूर्वपदत्वेन तत्र कः शब्दः अवशिष्टः अस्ति, माला इति। उत्तरपदेन भारिन् इति शब्दः अवशिष्टः वर्तते। अस्तु, किम् उदाहरणं दीयते तत् पश्यन्तु। मालभारी इति, मालभारी इति एकं रूपं साधनीयम्, उत्पलमालभारी इति द्वितीयं रूपं साधनीयम्, एवं किल। तत्र कथयति व्याख्याता, सुप्यजातौ णिनिस्ताच्छील्ये इति णिनिः, एवं किल। णिनिः नाम अत्र निश्चयेन तर्हि उपपदसमासः अस्ति इति अवगन्तव्यम्। अतः तत्र मालां बिभर्ति, तच्छीलम् अस्य, अतः मालायाः तदेव मालां भर्तुं शीलम् अस्य इति मालभारी इति। अतः माला अम् इत्यवस्थायां नाम माला अम् इति द्वितीयान्तात् तत्र भृधातोः सुप्यजातौ णिनिस्ताच्छील्ये इत्यनेन सूत्रेण णिनि इति प्रत्ययः भवति। का स्थितिः जायते, माला अम् णिनि, णिनि णित् अस्ति, तस्य इकारोऽपि गच्छति, इन् इति अवशिष्यते। अतः माला अम् भृ इन्, णित् अस्ति इति कृत्वा अचोन्यणिति इत्यनेन भृ इत्यत्र ऋवर्णस्य स्थाने वृद्धिः भवति, आर् इति वृद्धिः भवति। अतः माला अम् भ आर् इन्, भ आर् इन् इति मेलनेन भारिन् इति जायते। माला अम् भारिन्, कृदन्तत्वात् प्रातिपदिकसंज्ञा सुब्लुक्। ततः पूर्वं समासः अपि कर्तव्यः खलु। तत्र गतिकारकोपदानां कृद्भिः सह समासवचनं प्राक् उत्पत्तेः इति परिभाषाबलात् इदं कर्तव्यम्, उपपदमतिङ् इत्यनेन समासः वक्तव्यः। ततः प्रातिपदिकसंज्ञा, ततः सुब्लुक्, माला भारिन् इति तत्र समस्तपदं भवति। मालाभारिन् इत्यवस्थायाम् इष्टकेशिकामालानां चित्ततूलभारिषु इत्यनेन सूत्रेण तत्र माला इत्यस्य पूर्वपदस्य ह्रस्वः क्रियते। अतः
मालभारिन् इति तत्र रूपं सिद्ध्यति। इति तु मालान्ते पूर्वपदे भारिन् इति उत्तरपदे च उदाहरणम्। इदानीं इदानीं हा, इति मालान्ते पूर्वपदे न, माला इति पूर्वपदे, मालान्ते पूर्वपदे यदुदाहरणं भवति तत्तु अस्माभिः अग्रे द्रष्टव्यं वर्तते। तत् किम् उदाहरणमस्ति? उत्पलमालभारी इत्यस्ति तदुदाहरणम्। अतः तत्रादौ उत्पलस्य माला अथवा उत्पलानां माला, उत्पलमाला एवं विग्रहः कर्तव्यः। उत्पलं नाम कमलम्, उत्पलानि कमलानि, एवं किल। उत्पलमालां बिभर्ति यः सः उत्पलमालभारी भवति। अतः पूर्ववदेव समासः। पूर्वमस्माभिः मालाशब्दः एव स्वीकृतः, इदानीम् उत्पलमाला इति शब्दः तत्र स्वीकर्तव्यः। अतः भारी इत्यस्य निर्माणं यथा पूर्वं, नाम उपपदसमासम् आदाय एव अत्र सिद्धिः ज्ञातव्या। अतः उत्पलमाला भारिन् इत्यवस्थायाम् उत्पलमाला इति शब्दात् भारिन् इति शब्दे परतः तत्र उत्पलमाला इत्यत्र लकारोत्तरवर्ती यः आकारः तस्य आवर्णस्य ह्रस्वः भवति इत्यर्थः। अतः उत्पलमालभारिन् इति भवति। भारिन् इत्यत्र भवन्तः जानन्ति एव, सुप्रत्ययः आयाति, सौचैत्यनेन उपधादीर्घो भवति। उत्पलमालभारीन् सु हल्ङ्यादिना सोर्लोपः भवति, नलोपः प्रातिपदिकान्तस्य नलोपः इत्यनेन नलोपः भवति। उत्पलमालभारी इति प्रयोगः सिद्ध्यति। स्त्रीलिङ्गे अपि भवितुम् अर्हति। मालभारिणी, उत्पलमालभारिणी इति। मालभारिणी इति तत्र छन्दः अस्ति, लौकिकं छन्दः प्रसिद्धं वर्तते छन्दोग्रन्थेषु। अतः तस्य तद्वाचकस्य शब्दस्य, नाम छन्दोवाचकस्य शब्दस्य, मालभारिणी इत्यस्य शब्दस्यापि रूपसिद्ध्यर्थम् अस्माभिः अवश्यम् इष्टकेशिकामालानां चिततूलभारिषु इति सूत्रं स्मर्तव्यं। तेन तत्र ह्रस्वः अस्ति इति। समीचीनं भवतु। इमानि उदाहरणानि। व्याख्याता किं कथयति? हारिष्विति पाठान्तरम्। ओह, तथापि अस्ति वा? नाम सूत्रं कथं वर्तते? इष्टकेशिकामालानां चिततूलभारिषु, परन्तु सूत्रे भारिषु इत्यस्य स्थाने हारिषु इत्यपि दृश्यते। इष्टकेशिकामालानां चिततूलभारिषु इति, परन्तु तादृशः पाठः एतेन दृष्टः स्यात् क्वचित् व्याख्यात्रा, अतः तथा कथयन् अस्ति। तथा चेत् तर्हि तु मालहारी इति रूपं स्यात्, उत्पलमालहारी इति वा रूपं स्यात्, परन्तु अस्य पाठान्तरस्य चर्चा मूले तु न दृश्यते। ग्रन्थान्तरेषु अस्ति वा? तत्तु द्रष्टव्यं, तत्तु चिन्तनीयम् अस्ति। समीचीनम्, अस्तु। इदानीं तत्र अग्रिमं सूत्रं वयं पश्यामः। अग्रिमं सूत्रं किम् अस्ति तत्र दृष्टिं कुर्मः। अग्रिमं सूत्रं वर्तते कारे सत्यागदस्य इत्यस्ति। तस्य सूत्रस्य पदच्छेदं पश्यामः। कारे इति सप्तमी विभक्तेः एकवचनम् अस्ति। सत्यागदस्य इति षष्ठी विभक्तेः एकवचनम् अस्ति। अष्टाध्यायीक्रमे अपि बुद्धिं कुर्वन्तु। इष्टकेशिकामालानां सूत्रसङ्ख्या 65तमी, एवं किल। ततः
कारे सत्यागतस्य इति पश्यन्तु, सप्ततितमं सूत्रं वर्तते। नाम मध्ये कानिचन सूत्राणि त्यक्तानि। कानि सूत्राणि त्यक्तानि सन्ति? नाम अत्र न पठितानि, अन्यत्र पठिष्यन्ते। कित्यनव्ययस्य अग्रे पठिष्यते कृदन्तेषु। अरुर्द्विषदजन्तस्य मुं तदपि अग्रे पठिष्यते कृदन्तेषु। इच एकाचों प्रत्ययवच्च ततः वाचञ्यमपुरन्दरौ च ततः वाचञ्यमपुरन्दरौ च पर्यन्तानि सूत्राणि सर्वाणि अपि तत्र कृदन्तेषु पठिष्यन्ते प्रायः। अस्तु, ततः अग्रिमं सूत्रम् अत्र आगत्य पठ्यमानं वर्तते। कारे सत्यागतस्य समाससम्बन्धः अस्ति, अतः कृत्वा प्रायः। अस्तु, समाससम्बन्धः तु अन्येषु अपि वर्तते, परन्तु कृदन्तेषु अन्यानि सूत्राणि मध्ये त्यक्तानि किञ्चन प्रयोजनविशेषमादाय तत्र व्याख्यास्यन्ते इति मे भाति। विशेषेण तु तत्रैव पठित्वा अथवा दृष्ट्वा ज्ञातुं शक्यते। अस्तु, एतत् सूत्रं प्रति अस्तु, अनुवृत्तिः पश्चात् आदौ विग्रहं पश्यामः। विग्रहः अस्ति मानवः इति। सत्यागतस्य इत्यत्र अस्ति विग्रहः। कथं पदच्छेदः? सत्यञ्च अगदश्च सत्यागतम् इति। तस्य सत्यागतस्य एवं रीत्या पदच्छेदः अत्र द्रष्टव्यः। समीचीनं। ततः अरुर्द्विषदजन्तस्य मुम् इत्यस्मात् सूत्रात् मुम् इति अनुवर्तते। समीचीनम्। उत्तरपदे इति अधिकारस्तु वर्तते एव। अस्तु, इदानीं व्याख्यातारं पश्यामः, ततः सूत्रार्थं प्रविशामः। कारे सत्यागतस्य शेषपूर्णेन सूत्रं व्याचष्टे मुं स्यादिति। अरुर्द्विषदन्तस्य मुम् इत्यतः तदनुवृत्तेरिति भावः इति। मूले किम् उक्तवान्? मुं स्यात् तावदेव। नाम कारे इति कारशब्दः यदा परतः भवति तदा सत्यशब्दस्य अगदशब्दस्य च मुमागमो भवति इत्यर्थः। तं सूत्रार्थमेव सरलीकृत्य इतोपि व्याख्याता कथयन् अस्ति। सत्यस्य अगदस्य च कारे परे मुं स्यादिति फलितम्। नाम कार इति शब्दः परतः यदा भवति तदा सत्यशब्दस्य अगदशब्दस्य च मुमागमो भवति। मुमागमविधायकम् इदं सूत्रम्। परन्तु अस्मै मुमे तत्र समासस्य आश्रयः अपेक्षितः, अतः समासाश्रयविधिप्रकरणे अयं मुम् उपात्तः। अस्तु, अग्रे किं कथयति? सत्यङ्कार इति मूले उक्तं खलु। सत्यङ्कारः भावे घञ् सत्यस्य कारः इति विग्रहः। शपथकरणम् इत्यर्थः इति उच्यते। एवं किल? तद् सत्यस्य कारः इत्येव विग्रहः। अलौकिकविग्रहः कथं? सत्यङस्कारसु षष्ठीतत्पुरुषः प्रातिपदिकसंज्ञा सुब्लुक्। तत्र व्याख्याता कथयति भावे घञ् प्रत्ययः वर्तते। क्व? कारः इत्यत्र। एवं खलु? क्रियते इति कारः इति वा? भावार्थकघञ् प्रत्ययः अत्र उच्यमानः वर्तते। धात्वर्थः सिद्धापन्नः धात्वर्थः भावः। धात्वर्थे एव अत्र घञ् प्रत्ययः वर्तते इत्यर्थः। भावो नाम धात्वर्थः। अग्रे विस्तरेण पठिष्यते। अस्तु, तर्हि भावे इति एव सूत्रं प्रायः, तेन सूत्रेण घञ् प्रत्ययः अत्र भवति। सत्यस्य कारः नाम कः अर्थः? कः उक्तः? शपथकरणम् इत्यर्थः। शपथं नाम सङ्कल्पविशेषस्य स्वीकारः। अस्तु, तत्र
आम् समासः कृतः खलु समाससमये तत्र एतेन सूत्रेण अथवा समासं विधाय सत्यं समासं विधाय एव कारशब्दः परतः लभ्यते खलु। अतः कारे सत्यागतस्य इत्यनेन मुमागमः मुम् इत्यस्य तत्र म इत्येव अवशिष्यते। सः मित् प्रत्ययः, अतः मिदजोऽन्त्यात् परः इति परिभाषया अन्त्यः यः अच् तस्मात् परतः आगत्य तिष्ठति। सत्य इत्यत्र यकारोत्तरवर्ती यः तस्मात् परतः आगत्य मुं तिष्ठति। अतः तत्र का स्थितिर्जायते? सत्य मु कार इति। अतः ततः परं सत्यं कारः इति सत्यं कार इत्यवस्थायां मकारस्य अनुस्वारः मोनुस्वारः इत्यनेन सत्यंकार। ततः परम् अनुस्वारस्य यै परस्सवर्णः इत्यनेन सूत्रेण परसवर्णादेशः नाम अनुस्वारस्य ङ कवर्गचतुर्थः आगत्य तिष्ठति। सत्यंकारः सत्यंकार ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति सत्यंकारः इति उदाहरणं सिद्ध्यति। ततः अग्रे अगदङ्कारः इत्यस्ति। तत्र कथयति व्याख्याता गदो रोगः, गदः नाम रोगः, तस्य अभावः अगदः, एवं किल? तस्य अभावः अगदः कथयति अर्थाभावे अव्ययीभावे च सः तत्पुरुषस्य विकल्पोक्तेः इति अस्माभिः पूर्वं तत्पुरुषप्रकरणे प्रतिपादितमेव। नाम अभावार्थे अयं नै अर्थाभावे विद्यमानेन अव्ययीभावेन सह विकल्प्यते। नाम पक्षे अत्र अव्ययीभावसमासोऽपि भवति तत्पुरुषसमासोऽपि भवति। अत्र तु तत्पुरुषसमासः स्वीकृतः। अतः गदस्य अभावः अगदः इति। तर्हि अगदस्य कारः इति तत्र विग्रहः कस्य? अगदङ्कारः इत्यस्य। शपथग्रहणम् इति अर्थः कस्य? सत्यङ्कारः। शपथग्रहणकरणम् अथवा अगदस्य कारः नाम तादृशः वैद्यः यः नीरोगताम् उत्पादयति, नाम रोगराहित्यं करोति इति। अतः अगदस्य कारः एषः वैद्यः अगदङ्कारः इति वक्तुं शक्नुमः। तर्हि तत्र अगदस्य कारः इति लौकिकविग्रहः, अगदगंस्कारसु इति अलौकिकविग्रहः। कार इत्यत्र पूर्वदेव प्रत्ययः अवगन्तव्यः। ततः प्रातिपदिकसंज्ञा समासः षष्ठी तत्पुरुषः इति समासः तत्र कर्तव्यः। प्रातिपदिकसंज्ञा सुबुलुकु ततश्च अगदकार इत्यवस्थायां कारे सत्यागतस्य इत्यनेन मुमागमः अगदम् कार पूर्ववत् अनुस्वारः परसवर्णः अगदङ्कारः इति रूपं लभ्यते। समीचीनम्। अगदस्य कार इत्यर्थः इति कथयति व्याख्याता। अस्तु, स तु अर्थः ज्ञात एव। ततः किं कथयति पश्यन्तु। अस्तोश्चेति मूले वार्तिकं कथयति अस्तोश्चेति वक्तव्यम्। तत्र वार्तिकमिदम् अस्तोः षष्ठीविभक्तेः एकवचनम्। अस्तु इति क्रियापदप्रतिरूपकम् अव्ययम्। अस्ति इत्यपि अव्ययं वर्तते, क्रियापदमपि अस्ति, परन्तु अव्ययत्वेनपि व्यवहारः भवति। अस्तु इत्यपि क्रियापदरूपकम् अव्ययं भवति। लोटि यत् क्रियापदं भवति तस्य तद्रूपकम् अव्ययम् इदं भवति। समीचीनम्। तर्हि अस्तोः इति षष्ठ्यन्तं पदं च इति अव्ययपदम् इति अव्ययपदं वक्तव्यमिति प्रथमान्तं। कः अर्थः?
व्याख्यातारं पश्यन्तु। कारे मुमिति शेषः, नाम कार इति शब्दे परतः अस्तु इति अव्ययस्यापि मुम् इति भवति इत्यर्थः। समीचीनं। तर्हि तत्र कथं विग्रहः स्थापनीयः इति चेत् तत्र अस्तु इति तु अव्ययं भवति खलु, अतः तस्य षष्ठ्यन्तपरम् अर्थं मनसि निधाय अस्तु कारसु इति विग्रहः प्रदर्शनीयः खलु। नाम अस्तु एवं रीत्या यः कथयति सः, अथवा अस्तु एवं रीत्या यः मुखात् करोति अथवा कथयति सः अस्तुङ्कारः इति भवति। तर्हि विग्रहः कृतः अस्तु कारसु इत्यवस्थायां तत्र सहसुपा इत्यनेन समासः। यतः अव्ययम् अस्ति, अव्ययस्य वस्तुतः निश्चिता काचित् विभक्तिः न भवति इति कृत्वा सहसुपा इत्यनेन समासकथनं वरम्। अतः प्रातिपदिकसंज्ञा सुबुलुकु अस्तुकार इत्यवस्थायां तत्र अस्तोश्चेति वक्तव्यम् इत्यनेन वार्तिकेन मुमागमः अस्तु मकार अनुस्वारः मौनुस्वारः इत्यनेन अनुस्वारस्य यै परस्सवर्णः इत्यनेन परसवर्णे सति अस्तुङ्कारः इति तत्र रूपं सिद्ध्यति। यथा मम कृते कोऽपि वदति आगच्छतु भोजनं कुर्मः, तर्हि अहं वदामि अस्तु, तर्हि अहम् अस्तुङ्कारः अस्मि। अस्तुकारः इति न अस्तुङ्कारः अस्मि। अथवा एवं वाक्यप्रयोगं कर्तुं शक्नुमः। वयम् अद्य भ्रमणाय नगरं गच्छामः, किमत्र भवन्तः अस्तुङ्काराः सन्ति? आम्, वयम् अस्तुङ्काराः स्मः इति विशिष्टः प्रयोगः अस्ति एषः। अस्तु, भवतु नाम। अग्रे व्याख्याता किं कथयति? अस्त्विति तिङन्तप्रतिरूपकम् अव्ययम् अभ्युपगमे वर्तते। अभ्युपगमनविशेषे तत्र इदम् अव्ययं वर्तते इति, एवं खलु। नाम अभ्युपगमः नाम अवगमनपूर्वकं कस्यचित् विषयस्य स्वीकृतिः अथवा अङ्गीकारः अथवा तस्य कस्यचित् विषयस्य अङ्गीकारभवनम् अङ्गीकारसत्ताप्रकटनम् इति वा अर्थः अत्र गृहीतुं शक्यते। भवतु। अग्रे पुनः वार्तिकम् अत्र एकं वर्तते। वार्तिकम् एवं वर्तते। अत्र अस्मिन् सूत्रे बहूनि वार्तिकानि सन्ति, क्रमशः एकैकं पश्यन्तः गच्छामः। धेनोर्भव्यायाम् इति तत्र वार्तिकस्य पदच्छेदं पश्यन्तु। धेनोः षष्ठ्यन्तं, भव्यायां, भव्या इति शब्दस्य सप्तमी विभक्तेः एकवचनं भव्यायाम् इत्युच्यते। समीचीनं। तत्र वार्तिकस्य अर्थविषये किमपि कथयति वा व्याख्याता इति पश्यामः। किं कथयति? मुं वक्तव्यः इति शेषः, तावदेव। नाम धेनो नाम तदेव अरुर्द्विषजदन्तस्य मुम् इत्यतः यः आरब्धः मुं, तस्य मुमः एव इदं प्रकरणं। समासाश्रयता अत्र वर्तते इति कृत्वा अत्र इमानि सूत्राणि पठितानि। भवतु। तर्हि नाम धेनु इति शब्दस्य मुमागमः भवति कदा? भव्या इति शब्दे परतः। समीचीनं। तर्हि किं कथयति? धेनुं भव्या इति व्याख्याता नवप्रसवात् प्रागीयमुक्तिः भविष्यन्ति धेनुः इत्यर्थः।
भव्यगेयप्रवचनीयोपस्थानिजन्या प्लाव्यापात्या वा इति एकं सूत्रमग्रे पठिष्यते इति कर्तरि निपातनात् कृत्यप्रत्ययः। नाम तत्र आदौ तु अर्थः उक्तः अस्य शब्दस्य कस्य नाम कस्य नाम अस्य रूपस्य कस्य रूपस्य रूपं किं साधनीयं धेनुं भव्या इति रूपं साधनीयं। तर्हि धेनुं भव्या का भवति नाम नवप्रसवात् प्रागियम् उक्तिः। नाम यस्याः प्रथमतया नूतनः प्रसवः भविष्यति, नवप्रसवो नाम प्रथमतया यस्याः प्रसवः भविष्यति कस्याश्चित् गोः, अतः ततः प्राक् एषा उक्तिः नाम धेनुं भव्या नाम भविष्यन्ति धेनुः इत्यर्थः। नाम एषा धेनुः भविष्यति इत्यर्थः। यतः प्राप्तप्रसवायाः एव नाम धेनुः। या तावत् शैशवावस्थायां बाल्यावस्थायां वा भवति गौः, तस्याः कृते अथवा गोशावकः तस्याः कृते धेनुः इति व्यवहारो न भवति। यस्याः या सवत्सा भवति सा धेनुः इत्युच्यते। समीचीनम्। अतः नाम या भविष्यति नाम यस्याः प्रसवः भविष्यति सा धेनुः इति। तर्हि तत्र भव्या इति शब्दः तत्र कृत्यप्रकरणे पठितः। तत्र भावकर्मणोः एव कृत्यप्रत्ययाः भवन्ति। तर्हि भव्या इत्यत्र यः प्रत्ययः दृश्यते यत् वा ण्यत् वा यः कोऽपि वा सः भावकर्मणोः एव भवेत् खलु इति कृत्वा तथा न कृत्यप्रत्ययेषु अपि केचन शब्दाः कर्तरि अपि निपातिताः। तदर्थमेकं सूत्रम् अग्रे पठिष्यते। भव्यगेयप्रवचनीयोपस्थानीयजन्या प्लाव्यापात्या वा इत्यनेन सूत्रेण कर्तरि भव्यशब्दः निपात्यते। अतः कर्तृर्थे एव अत्र भव्यशब्दस्य प्रयोगः भवद्भिः अवगन्तव्यः इति अग्रे कथयति। धेनुश्चासौ भव्या च इति विग्रहः इति कथयति। इति कर्मधारयः वा पश्यामः। अस्तु, कर्मधारयः अस्ति चेदपि अत्र भव्याशब्देन पूर्वं भाव्यं खलु विशेषणशब्दः भव्या इति शब्दः वर्तते, तेन पूर्वं खलु भाव्यम्। अतः कथयति अग्रे मयूरव्यंसकादित्वात् भव्याशब्दस्य परनिपातः। मयूरव्यंसकादयः इत्यादिना सूत्रेण अत्र समासः अवगन्तव्यः भवद्भिः। तेन समासवशात् अत्र विशेषणस्य भव्याशब्दस्यापि पूर्वनिपातः न परतः निपातः अवगन्तव्यः। अतः धेनुभव्या इति रूपं सिद्धं भवति। एवं किल। तेन अत्र धेनुभव्या इत्यवस्थायां वार्तिकं यदस्माभिः पठ्यमानं वर्तते धेनोर्भव्यायां धेनुशब्दस्य मुमागमः धेनु म भव्या इति। तत्र मौनुस्वारः इत्यनेन अनुस्वारः भवति धेनुं भव्या। अनुस्वारस्य यै परसवर्णः इत्यनेन तस्य अनुस्वारस्य पुनः मकारः एव लभ्यते। अतः धेनुं भव्या इति प्रयोगः सिद्ध्यति। ताबन्तः अयं शब्दः इति कृत्वा सुप्रत्ययः याति हल्ङ्यादिना सोर्लोपे सति धेनुं भव्या इति प्रयोगः सिद्ध्यति। समीचीनम्। अग्रे गच्छामः। अग्रे किं कथयति? लोकस्य प्रण इति, अर्थात् वार्तिकम् अस्ति मूले एकं पश्यन्तु। लोकस्य प्रुणे। इदानीं यस्य मुमागमः कर्तव्यः सः शब्दः भिन्नः वर्तते। लोक इति शब्दः वर्तते। यस्मिंश्च शब्दे परतः अयं मुमागमः भवति सः अपि शब्दः परिवृत्तः। पृण इति सः शब्दः। एवं खलु। मुं वक्तव्यः इति शेषः। नाम लोक इति शब्दस्य पृणशब्दे परतः मुं वक्तव्यः इत्यर्थः। एवं खलु। तत्र लोकं पृणाति एवं रीत्या
अग्रे रूपसिद्धिविशेषः अग्रे वक्ष्यते अत्र। कथयति व्याख्यातारम् अनुसरन्तु। किं कथयति? ननु लोकं प्रणीति इति विग्रहे कर्मणि अणि नाम कर्मण्यण् इत्यनेन सूत्रेण कर्मण्यणि लघूपदगुणे रपरत्वे पर्ण इति स्यादित्यत आह। नाम पश्यन्तु, अत्र उपपदसमासः वर्तते। पृ इति धातुः वर्तते तत्र क्रयादिगणस्थः व्याप्त्यादिषु अर्थेषु। नाम समग्रे अपि लोके यः व्याप्तः सः लोकप्रणः इति तत्र अर्थः उदाहरणस्य आहत्य ज्ञातव्यः भवतु। अत्र समासः आदौ वक्तव्यः खलु, प्रक्रिया खलु वक्तव्या। लोकप्रण एतावत्पर्यन्तं या प्रक्रिया वर्तते तावत्पर्यन्तं अस्माभिः प्राप्तव्यं, ततः परमेव खलु मुमागमः यदा पृण इति शब्दः सेत्स्यति लोक इति पूर्वपदे सति। अतः तत्र यदि कर्मण्यण् इति कुर्मः, लोकं प्रणीति इत्येव विग्रहः कर्तव्यः। लोकं प्रणीति इत्यवस्थायां कुम्भं करोति इत्यादिवत् लोक अम् इत्यस्मात् पृ इति धातोः यदि अण् प्रत्ययः कृतः तर्हि का स्थितिः? तत्र लोक अग्रे धातुः पृण इति अस्ति, नैव, धातुस्तु पृ इत्येव अस्ति। तर्हि व्याख्याता किं कथयन् अस्ति पश्यन्तु। कर्मणि अणि लघूपधगुणे रपरत्वे पर्ण इति स्यात् इति। परन्तु प्रुणाति इत्यत्र धातुः कः? लोकं प्रणति, लोकं प्रणीति इति उक्तवान् एषः। प्रणीति इति वक्तव्यं वा प्रणति इति वक्तव्यं वा? धातुस्तु पृण वर्तते। एकक्षणम्, एषः धातुः सम्यक्तया भविष्यति द्रष्टव्यः। पृण इति धातुः वर्तते भोः, पृ इति धातुः नास्ति, पृण इति धातुः। तर्हि व्याख्याता तत् पृण इति धातुः अस्ति यदि, किङ्गणीयः एषः धातुः? एकक्षणं पश्यामः। आम्, अत्र पृणप्रीणने इति धातुः वर्तते, तुदादिगणीयः। पृणति इति रूपं भवति। व्याख्यात्रा पृणाति इति उक्तं खलु, अतः तद् दृष्ट्वा मम भ्रमः जातः। पश्यन्तु, सः किं विग्रहं कथं लिखितवान्? लोकं पृणाति इति। कथं तथा सम्भवति? क्रयादिगणः धातुः नास्ति एषः पृ इति, यत् श्ना इति प्रत्ययं करिष्यति भवान्। एषः तुदादिगणस्थः धातुः, अतः पृणति इत्येव प्रयोगः तत्र भविष्यति। अस्तु, इदानीं सम्यक्, इदानीम् अभ्रमः जातः, पूर्वं भ्रमः जातः आसीत्। पुनः पश्यन्तु, तर्हि लोकं प्रणति इति वक्तव्यम्, अपि च कस्मिन्? प्रीणने इति अर्थे सः धातुः भवति। अस्तु, प्रीणनं नाम तृप्तिविशेषः, सन्तर्पणम्। अस्तु, भवतु नाम। तर्हि लोकं प्रणति इति विग्रहे यदि कर्मणि अण् प्रत्ययः अत्र कृतः तर्हि का स्थितिः भविष्यति? लोक अम् अण् इत्यवस्थायां तत्र अग्रे कथयति लघुपदगुणे, लघुपदगुणः भविष्यति। रपरत्वे च पर्ण इति रूपं स्यात्। यतः धातुः कः? पृण, ततः अण् प्रत्ययः, पृण अण्, ततः पुगन्तलघुपदस्य च इत्यनेन गुणः प्राप्नोति। गुणः यदि प्राप्तः तर्हि पर्ण इति रूपं स्यात्। परन्तु रूपम् अस्माकं कृते किम् अपेक्षितम् आहत्य? लोकं पृणः इति प्रयोगः अपेक्षितः, लोकं पर्णः इति प्रयोगः नापेक्षितः। समीचीनम्। अतः रपरत्वे यदि अण् कुर्मः तर्हि तत्र गुणस्य प्राप्तिः भवति लघुपदगुणे सति।
अतः पर्ण इति स्यात् इत्यतः आह। तर्हि अत्र कः उपायः कर्तव्यः येन पृण इत्येव अकारान्तम् उत्तरपदं परतः लभ्येत। गुणयुक्तं नाम गुणरहितः अकारान्तः पृण इति शब्दः परतः लभ्येत। गुणयुक्तः पर्ण इति अकारान्तः परतः न लभ्येत। तदर्थम् उपायं कथयन् अस्ति। किं कथयति? पृण इति मूलविभुजादित्वात् क इति तत्र मूले पश्यन्तु। पृण इति मूलविभुजादित्वात् कः इति तत्र एकं वार्तिकम् अस्ति। तद् वार्तिकम् एवं भवति। कप्रकरणे मूलविभुजादिभ्यः उपसङ्ख्यानम् इति। नाम कप्रकरणे सति, नाम कप्रकरणं कप्रत्ययसम्बद्धं प्रकरणं यत्र भवति, यत्र पठ्यते, तत्र अष्टाध्याय्यां कृदन्तेषु तत्र मूलविभुजादिभ्यः उपसङ्ख्यानं नाम मूलविभुजादयः ये सन्ति शब्दाः धातवः वा तेभ्यः क इति प्रत्ययः वक्तव्यः इति। अतः अत्र अण् प्रत्ययः न कर्तव्यः, क इति प्रत्ययः वक्तव्यः। तच्च वार्तिकम् अस्माभिः अग्रे पठिष्यते, स्पष्टता भविष्यति। अस्तु, तर्हि मूलविभुजादिभ्यः इत्यनेन वार्तिकेन यदा क प्रत्ययः क्रियते तदा का स्थितिः? लोक अं पृण क। पृण इति अणकारान्तः धातुः पृण इति। क इति प्रत्ययः कित्, तस्य अ अवशिष्यते। लोक अं पृण अ। इदानीम् अत्र पुगन्तलघुपदस्य च इत्यनेन गुणः न भवति। कुतः? ङिति च। एषः क इति प्रत्ययः कित् वर्तते इति कृत्वा प्राप्तस्य गुणस्य निषेधः भवति। सः गुणः अत्र न प्राप्तः एव भवति इत्येव वक्तव्यम्। अतः पृण इत्यत्र विद्यमानः यः ऋवर्णः, तस्य ऋवर्णस्य गुणः न भवति, सः तथैव तिष्ठति। अतः लोकपृण इत्यवस्थायां लोकस्य पृणे इति यद् वार्तिकम् अस्माभिः पठ्यमानं वर्तते, तेन वार्तिकेन मुमागमः। लोक म पृण, तत्र मौनुस्वारः इत्यनेन अनुस्वारः लोकं पृण इति। वापदान्तस्य इत्यनेन विकल्पेन परसवर्णत्वमपि भवितुम् अर्हति। अतः मध्ये मकारस्यापि श्रवणं भवितुम् अर्हति। अतः लोकं पृण इति। एवमेव प्राक्तनेषु रूपेषु अपि सर्वत्र भवन्तः विकल्पेन अनुस्वारं परसवर्णञ्च वापदान्तस्य इत्यनेन कर्तुं शक्नुवन्ति, क्लेशो नास्ति। नाम अनुस्वारोऽपि शुद्धः, म इति वर्णोऽपि शुद्धः। एवमेव कारे सत्यागतस्य इत्यस्य उदाहरणेषु अपि ङकारोऽपि शुद्धः, अनुस्वारोऽपि शुद्धः इति वापदान्तस्य इत्यस्य प्रवृत्त्या। तच्च सूत्रं सन्धिप्रकरणे भवद्भिः पठितं भवतु। अग्रे प्रविशामः। व्याख्यायाम् एतद् वार्तिकसम्बद्धः विचारः अपि सम्पन्नः। इदानीम् अग्रिमं वार्तिकं वर्तते। कथम् अस्ति तद् वार्तिकम्? इत्येनभ्यासस्य इति। तत्र इत्ये इति इत्य इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। ततः अभ्यासस्य इति षष्ठीविभक्तेः एकवचनं भवति। रूपं तु साधनीयम् अस्माभिः। तत्र इत्येनभ्यासस्य द्वितीयं पदं वार्तिके किं वर्तते? अभ्यासस्य इति न अनभ्यासस्य इति खलु। इत्ये पदच्छेदः कथम्? इत्ये अनभ्यासस्य इति। इत्ये इति सप्तम्यन्तम्, अनभ्यासस्य इति षष्ठ्यन्तम्। नाम अनभ्यास इति यः शब्दः, तस्य शब्दस्य मुमागमः भवति कदा? इत्या इति शब्दे परतः। अतः अनभ्यासमित्यः इति अस्माभिः वस्तुतः रूपं साधनीयं वर्तते। वार्तिकस्य अर्थः कः? इत्यशब्दः यदा परतः भवति तदा अनभ्यास इति शब्दस्य मुमागमः भवति, तावदेव। अस्तु,
व्याख्यातारं पश्यामः सः कथं किं किं बोधयन् अस्ति इति। अभ्यासः नाम समीपं, समीचीनम्। अनभ्यासं नाम दूरं। द्वितीयान्तम् इदं नाम अनभ्यासम् इति द्वितीयान्तं। वस्तुतः अभ्यासः समीपम्, अनभ्यासः दूरम् इति वक्तव्यम्। अनभ्यासम् इति द्वितीयान्ततया पठितवान् एषः। स्पष्टतार्थम्। अग्रे कथयति इणधातोः प्रापणार्थकात् एतिस्तुषा स्मृदुरुषः क्यप् इति एकं सूत्रम् अग्रे पठिष्यते। इत्यादिना क्यप् कस्मात् इणधातोः, एवं किल। तर्हि अत्र क्यपि सति इत्यति रूपं सिद्ध्यति, तत्र इ भवति। एतिस्तुषा सुहृदृजुषः क्यप् इत्यनेन क्यप् प्रत्ययः इ क्यपः या अवशिष्यते, इणः इणधातोः इ इति अवशिष्यते। अतः इ य इत्यवस्थायां तत्र ह्रस्वस्य पितिकृति तुक् इत्यनेन सूत्रेण तुगागमः भवति। मध्ये त् इति नाम इ इति ह्रस्वः वर्तते, तस्य तुगागमः भवति। अतः तत्र इ त् य इत्य इति शब्दः सिद्धः भवति। इणधातुः अत्र प्रापणार्थकः, तत् चिन्तयन्तु। तर्हि कथं विग्रहः इति चेत् अनभ्यासम् इत्यः, अनभ्यासं प्रापितः इत्यर्थः भवति। अनभ्यासञ्च नाम समीपस्य विरुद्धार्थः। अभ्यासः समीपम् इति पठितं खलु, अतः अनभ्यासः दूरम्, अतः अनभ्यासम् इत्यः एवं विग्रहः भवति अत्र। कथं द्वितीया अत्र इति चेत् तद्वार्तिकमस्माभिः पूर्वं पठितं वर्तते समासप्रकरणे। कथयति गम्यादीनाम् उपसङ्ख्यानम् इति नैव, द्वितीया तु अत्र केन कर्मणि द्वितीया खलु एषा, अतः कर्तृकर्मणोः कृति न, तेन तु षष्ठी भवति खलु, कर्तृकर्मणोः कृति इत्यनेन षष्ठी भवति। द्वितीया कथं, द्वितीया चेत् कर्मणि द्वितीया इत्येव किल। न वा, दूरतः परिहर्तव्यः इति अर्थः भवति। अनभ्यासम् इत्यः नाम अनभ्यासं प्रापितः इत्यर्थः वर्तते खलु, अतः कर्मत्वादेव द्वितीया वक्तव्या अत्र, एवं किल। अतः ततः परं कर्मत्वाद्वितीयायां सत्यां तत्र गम्यादीनाम् उपसङ्ख्यानम् इति वार्तिकं यत् पठितम् अस्माभिः, तेन द्वितीया न समासः, द्वितीया समासः, द्वितीया तत्पुरुषसमासः तेन विधीयते इति। अत्र जिज्ञासा मम का जाता वर्तते इति चेत्, इत्य इति येन सह समासः क्रियमाणः वर्तते तस्य कृदन्तत्वं वर्तते खलु। एतिस्तुषा सुहृदृषः क्यप् इति इत्यस्य कृदन्तत्वं वर्तते। कृदन्तत्वं यदि अस्ति तर्हि तत्र कर्तृकर्मणोः कृति कर्म यदि अस्ति अत्र किं, यः अनभ्यासः वर्तते न, अनभ्यास इति कर्म वर्तते, दूरार्थे प्रयुक्तः यः शब्दः अनभ्यास इति तत्कर्म वर्तते। अतः कर्मत्वात् तस्मिन् कर्मणि षष्ठी न भवति वा इति। अनभ्यासम् इत्यः, अनभ्यासमित्यः इति रूपं साधनीयं। तर्हि एकवारम् अस्माभिः ग्रामङ्गमी इत्यादिषु द्वितीया भवति खलु, तत्र गम्यादीनाम् उपसङ्ख्यानम् इत्यत्र तत्र गम्यादौ यद्यपि इत्यशब्दः अन्तर्भूतः, परन्तु इत्य इत्यस्य तत्र कृदन्तत्वात्
कृद्योगषष्ठी कुतो न भवति इति मम जिज्ञासा। अतः एकवारं तत्रत्यं स्थलं दृष्ट्वा अत्र निर्णेतव्यम्। अतः सकृत् पश्यामि तत्र कर्तृकर्मणोः कृते या षष्ठी अत्र प्राप्यमाणा वर्तते तस्याः निषेधं तु अहं न पश्यामि। कुतः? यत्र पश्यन्तु भवन्तः, अत्र एतेन गम्यादीनाम् उपसङ्ख्यानम् इत्यनेन द्वितीयासमासः इत्युच्यते। द्वितीयासमासः यदि उच्यमानः वर्तते तर्हि द्वितीया खलु अपेक्षिता क्व? अनभ्यासम् इति द्वितीयान्तं यदुच्यते तत्र द्वितीया खलु अपेक्षिता। द्वितीया यदि अपेक्षिता तर्हि अनभ्यासम् इत्यः इति खलु वक्तव्यं। द्वितीया कथं वक्तव्या? कर्मत्वात् खलु द्वितीया वक्तव्या। नाम अनभ्यासशब्दः अत्र कर्म स्यात् इति खलु। परन्तु कर्मणि या द्वितीया वर्तते सा द्वितीया तां द्वितीयां प्रबाध्य तु कर्तृकर्मणोः कृते इत्यनेन कृद्योगषष्ठी खलु प्राप्ता भवति। अतः तत्र कृद्योगषष्ठीद्वारा अनभ्यासस्य तत्र इत्यः इति वक्तव्यं। तथा चेत् समासः गम्यादीनाम् उपसङ्ख्यानम् इत्यनेन न युज्येत खलु इत्यस्ति। अपि च ग्रामं गमि इत्यत्र तु यद्यपि गमि इति अपि तत्र कृदन्तत्वमेव भजते, परन्तु तत्र नाम कृद्योगषष्ठी प्राप्ता भवति, परन्तु तस्याः निषेधः तु तत्र अकेनोर्भविष्यदाधमर्ण्ययोः इत्यनेन क्रियते। यथा अकेनोः तत्र इन् इति पठितः, गमि इति इन्नन्तः, अतः तत्र कर्मणि द्वितीया एव भवति इति कृत्वा गम्यादीनाम् उपसङ्ख्यानम् इत्यनेन समासः उच्यते। अत्र तु का स्थितिः अस्ति इति चेत् अत्र अस्माकम् अनभ्यासम् इत्यः इत्यत्र अनभ्यासी इति अस्तु, कर्मत्वात् अपि द्वितीयां यदि कथयामः तर्हि अत्र द्वितीया नाम अत्र कृद्योगद्वारा नाम कृदन्तत्वं कस्य वर्तते? इत्यस्य वर्तते। एतिस्तुषा स्मृदृशः क्यप् इति क्यप् प्रत्ययः यः विहितः अस्माभिः, सः क्यप् प्रत्ययः अत्र नाम कीदृशः वर्तते? कृत् प्रत्ययः वर्तते। गम्यादीनाम् उपसङ्ख्यानम् इति वार्तिकं किं कथयति? नाम गम्यादिप्रकृतिकैः सुबन्तैः द्वितीयान्तं समस्यते इति तेन उच्यते, एवं खलु? अतः तत्र अस्माभिः उदाहरणं किम् अवलोक्यते? तत्र उदाहरणम् एतदेव खलु, ग्रामं गमि ग्रामगमी इति उदाहरणं खलु उच्यते। तर्हि तत्र कृद्योगषष्ठी निषेधः कृतः, नाम कृद्योगषष्ठी न भवति, द्वितीयान्तता एव भवति इति। यथा तत्र ग्रामम् इति कर्म अस्ति, ग्रामं गमिष्यति इति तत्र कर्म वर्तते, अतः कर्मत्वात् तत्र द्वितीया उच्यते। एवमेव अत्रापि कर्मत्वादेव द्वितीया वक्तव्या खलु। नाम अभ्यासम् इत्यः इत्यः नाम प्रापितः। तर्हि प्रापितः कः? प्रापितः इति अर्थः तत्र इत्यः इत्यस्य इण् धातुः प्रापणार्थः खलु अत्र स्वीकृतः वर्तते। तर्हि प्रापणार्थः नाम ग्रामं प्रापितः इत्यर्थः। नाम तदेव उक्तवान् एषः पूर्वम्, इण् धातोः प्रापणार्थकात्। इणगतौ इत्यपि धातुः वर्तते, प्रापणार्थोऽपि तस्य वर्तते इति कृत्वा अत्र क्यप् प्रत्ययः भवति। तर्हि क्यबन्तस्य तु कर्म इदं स्यात् खलु। किम्? अभ्यासम् इति द्वितीयान्तं यद्वर्तते तद्द्वितीयान्तं कर्म स्यात् खलु। कर्मत्वात् यदि द्वितीया लब्धा तर्हि तु कर्तृकर्मणोः कृति इत्यनेन तत्र द्वितीया न स्यात्, षष्ठी स्यात्। द्वितीया यदि न स्यात् तर्हि गम्यादीनाम् उपसङ्ख्यानम् इत्यनेन समासः अपि तत्र वक्तुं न शक्यते। अतः एषा व्याख्या अत्र चिन्तनीया। प्रकारान्तरेण पश्यामः यदि, तर्हि अभ्यासम् इति द्वितीया अत्र प्रकारान्तरेण सिद्ध्यति वा? नाम कर्मद्वितीया न एषा,
कर्मद्वितीया यदि एषा न स्यात् तर्हि तु कर्तृकर्मणोः कृति इति कर्मणि षष्ठी न प्राप्ता भविष्यति, न वा? परन्तु प्रकारान्तरेण द्वितीया कथं? तत्र प्रकारान्तरेण द्वितीया तु नावबुध्यते मया। यदि प्रकारान्तरेण द्वितीया अत्र स्यात् तर्हि तु विषयः भिन्नः, परन्तु कर्मणि नाम कर्मणि द्वितीया एषा इत्येव भाति। कर्मणि द्वितीया यदि, तर्हि तु काचित् समस्या अत्र भवितुम् अर्हति अस्मिन् व्याख्याने, अस्य व्याख्यानस्य स्वीकारे। तर्हि किं कर्तव्यं? तर्हि षष्ठीविभक्तिः वा अत्र स्वीकर्तव्या? परन्तु तदेव कर्तृकर्मणोः कृति इत्यनेन षष्ठीविभक्तिः यदि स्वीकृता तर्हि ततः परं समासः अपि तत्र चिन्तनीयः। यतः कृद्योगाषष्ठी न समस्यते इति अपि उच्यते। तथा चेत् अत्र उपायान्तरम् अपि द्रष्टव्यम्। उपायान्तरं कथम् अस्ति चेत् तद् अहं भवतां कृते एकम् उपायम् अत्र कथयामि। तत्र काशिकाग्रन्थे यत्र इदं वार्तिकं पठ्यते तस्मिन् नाम तत्रापि अस्मिन् सूत्रे एव पठ्यते, नाम कारे सत्यागतस्य इत्यत्रैव पठ्यते। तत्र इदम् उदाहरणं यद्दत्तं वर्तते अभ्यासमिदम् इति, तत्र व्याख्याने अभ्यासमित्यः इति क्षन्तव्यः, अभ्यासमित्यः इति। तत्र अभ्यासमित्यः इत्यस्य व्याख्याने न्यासकारः कथयति, जिनेन्द्रबुद्धिः इति कश्चन तत्र वर्तते, सः कथयति। किं कथयति? तस्य व्याख्यानं नाम अस्य विग्रहं कथयति, अत्र समासं कथयति। पश्यन्तु, तस्य विग्रहं ध्यानेन शृण्वन्तु। सः किं कथयति? अनभ्यासं दूरम् इत्यं, नाम आदौ अनभ्यासम् इत्यस्य अर्थं कथयति। सः अनभ्यासशब्दं नपुंसकलिङ्गे स्वीकृतवान्। अनभ्यासं दूरम् इति कथयति। तदनन्तरम् इत्यम् इत्यस्य अर्थं कथयति गन्तव्यम् इत्यर्थः। तदनन्तरं विग्रहं समग्रं शृण्वन्तु। अनभ्यासं दूरम् इत्यं गन्तव्यम् अस्य इति अनभ्यासमित्यः इति बहुव्रीहिसमासः तेन स्वीकृतः वर्तते। अत्र अवधानं कुर्वन्तु। अर्थात् अनभ्यासम् इत्यम् अस्य, इत्यं नाम गन्तव्यम् इति। तत्र इत्येति कृतप्रत्ययः, कृत्सु अपि कृत्यप्रत्ययः, अतः तद् कर्मणि स्वीकृतः वर्तते सः प्रत्ययः। अतः अनभ्यासम् इत्यम् अस्य इति अनभ्यासमित्यः इति तत्र तेन बहुव्रीहिसमासः स्वीकृतः। बहुव्रीहिसमासे स्वीकारे तु क्लेशः एव नास्ति। अनभ्याससु इत्यसु प्रातिपदिकसंज्ञा सुब्लुक्, समासः केन? तद् अनेकमन्यपदार्थ इत्यनेन बहुव्रीहिसमासः, प्रातिपदिकसंज्ञा सुब्लुक्। अतः अनभ्यास इत्य इति लभ्यते। अनभ्यास इति लब्धः यदि, तर्हि क्लेशः एव नास्ति। अस्माभिः यद् वार्तिकं पठ्यमानं वर्तते, किं वार्तिकं पठ्यमानं वर्तते? इत्येनभ्यासस्य। अतः इत्य इति शब्दे परतः तत्र अनभ्यास इति शब्दस्य मुमागमः। ततः किं भविष्यति? अनभ्यास म इत्य मेलनेन अनभ्यासमित्य, सुसस्यरुक्ते विसर्गे सति अनभ्यासमित्यः इति प्रयोगः सिद्ध्यति। समीचीनं। तदेव तस्य अर्थम् अग्रे कथितवान्। दूरतः परिहर्तव्यः इत्यर्थः। मूले अर्थः उक्तः खलु, दूरतः परिहर्तव्यः। तद्विषये किं कथयति? अग्रे व्याख्यातारं पश्यन्तु। नाम व्याख्यातुः एतावान् भागः तु चिन्तनीयः एव। यः भागः मया उक्तः एव। कः? नाम अभ्यास इति समीपम्, अनभ्यासं दूरम् इति द्वितीयान्तं। दूरं यदि अस्ति तर्हि तत्तु द्रष्टव्यं। दूरशब्दयोगे यद्यपि द्वितीया अपि अस्माभिः पठिता अस्ति, अतः द्वितीयायाः प्रकारान्तरम् अत्र निश्चयेन अस्माभिः चिन्तनीयम् अस्ति। कदाचित् सङ्गतिः भवितुम् अर्हति, परन्तु यदि कर्मणि द्वितीया एषा नास्ति तर्हि तु अत्र सङ्गतिः भवितुम् अर्हति। परन्तु कर्मणि द्वितीया यदि अस्ति तर्हि तु कर्तृकर्मणोः कृति इत्यस्य प्राप्तिः निश्चयेन भवत्येव। प्रकारान्तरेण द्वितीया अत्र चिन्तनीया, अथवा काशिकायाः व्याख्यातुः अनुसारं यत् समाधानं मया उक्तं, नाम अत्र बहुव्रीहिसमासः गृह्यतां, तदनुसारणम् अपि अस्य सिद्धिः भवितुम् अर्हति। अतः अत्र किं भविष्यति चेत्
तदेव मुमागमः अग्रे सुब्लुकि मुम् इति कथयति दूरं प्रापयितव्यः इत्यर्थः। तर्हि दूरं प्रापयितव्यः इति अर्थं स्वयमेव स्फुटतया कथयन् अस्ति खलु व्याख्याता। तर्हि दूरम् इति कर्म एव अस्ति इत्येव भाति। तर्हि कर्मणि एव द्वितीया अस्ति। कर्मणि द्वितीया तर्हि तु षष्ठ्या कृद्योगषष्ठ्या तत्र भाव्यमेव खलु इति। अतः नितरां चिन्तनीया एषा व्याख्या। अस्तु, तर्हि कथयति न तु समीपम् इत्यर्थं मनसि निधाय आह, नाम समीपं न प्रापयितव्यः, दूरं प्रापयितव्यः इत्यर्थः। तत्र कथयति यथा अनभ्यासशब्दस्य दूरार्थः इति स्फुटतया अस्माभिः पठितः एव खलु। निधाय आह दूरतः परिहर्तव्यः इत्यर्थः, नाम दूरतः एव यस्य परिहारः कर्तव्यः इति, नाम यस्य समीपे न गन्तव्यम् इति। अतः एते विचाराः अत्र सन्ति। अस्तु, अत्र अहं द्रक्ष्यामि यदि द्वितीयायाः किञ्चन प्रकारान्तरं यदि मम भाति तर्हि अहं निश्चयेन अत्र वदिष्यामि। अन्यथा अस्माभिः याः मया अन्याः सङ्गतयः उक्ताः ताः सङ्गतिः मनसि निधाय एव अत्र समन्वयनं कर्तव्यं। यदि विशेषं पश्यामि द्वितीयायाः विधाने तर्हि अग्रिमपाठे कथयिष्यामि। अन्यथा एवमेव अत्र सङ्गतिं चिन्तयन्तु, अपि च व्याख्या तु एषा चिन्तनीया इत्येव भवन्तः मनसि स्थापयन्तु। भवतु नाम अद्यतनपाठस्य मङ्गलम् अत्रैव भवति। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रिमं वार्तिकम् आदाय वयं श्वस्तनपाठे अग्रिमे पाठे उपस्थिताः भविष्यामः। एवञ्च अस्य प्रकरणस्य अयं तत्र 12 पाठः, समासाश्रयविधिप्रकरणस्य 12 पाठः अपि समाप्तिं गतः। सर्वेभ्यः श्रोतृभ्यः नमः।